नमो भगवते रुद्राय नमस्ते रुद्रमन्यममुतो दैहते नमः नमस्ते अस्तुधन्वने बाहुभ्यामुदते नमः या जगिषुः शिवतमा शिवं बभूवते धनुः शिवाशरौजाजातपतजानो रुद्रमृडज या ते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजादिविशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रतां गुरुमाहि पुंसेः पुरुषं जगत् शिवे नवतसाद्वाजिरिशाञ्छा वदामसि यथा नः सर्वविद्जगदयक्ष्मकुं सुमना असते अध्यबोधदधिभक्ता प्रथमो दीप्योऽभिषते अहेगश्च सर्वास्ताम्रो अर्णमुदबभ्रुस्सु मङ्गलः ये चेवागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाखं हेम धीमहे असौजो वसन्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदः ऋजः उतैनं विश्वा भूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतो दैषवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः या दहिषुः शिवतमा शिवं बभूवते धनुः शिवाशरव्याजातपतजानो रुद्रमृडज या ते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजाजिरिशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रतां गुरुमाहि पुंसेः पुरुषं जगत् शिवेन वचसा त्वादिदिशाच्छा वदामसि यथा नः सर्वविद्जगदयक्ष्मकुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहेगुश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं खेदधीमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदः ऋजः उतैनं विश्वाभूतानि सदृष्टे उभाभ्यामुदते नमो बाहुभ्यां तपधन्मने परिते धन्मनो हेतिरस्मान् वृणक्तु विश्वतः अथो जयिषुभिस्तभारे अस्मन्निधेहितम् नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय गृहीमते पथीनां पतये नमो नमो बभ्रटाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीगिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राजातताविने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रणे वानिजाय कृक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय उषधीनां पतये नमो नमो उच्चैर्घोषाणां कन्दयते पत्नीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनः व्याधिनीनां पतये नमो नमः रघुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिनशिशुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेदवे परिचरायारण्यानां पतये नमो नमस्त्रिकाभिभ्यो निघाकुं सद्भ्योमुष्णतां पतये नमो नमो शिवभ्यो नत्पञ्चरभ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम युषुमभ्यो धन्वाभिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आजत्सभ्यो विशतभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नम आसीनेभ्यश्च ज्ञानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठभ्यो धावभ्यश्च वो नमो नमः सभाभ्यश्च सभापतिभ्यश्च वो नमो नमः अश्वेभ्योऽष्टपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमः मुकनाभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो
गणेभ्यो गणपतिभ्यस्तमो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तमो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तमो नमो नमो रथिभ्यो रथेभ्यस्तमो नमो नमो रथेभ्यो रथपतिभ्यस्तमो नमो नमः सेनाभ्यस्तेनाभ्यस्तमो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यस्तमो नमो नमः दक्षभ्यो रथकारेभ्यस्तमो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः कुञ्जिष्टेभ्यो विहारेभ्यस्तमो नमो नमः विषुभ्यो धर्मकृभ्यस्तमो नमो नमो मृगतिभ्यश्च नमो नमः श्रभ्यश्रपतिभ्यस्तमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकन्धाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वाय